नमो नमस्ते भो नमो नमः सर्वाभ्यः सर्वापतिभ्यश्च भो नमो नमः सर्वेभ्यः सर्वादिभ्यश्च भो नमो नमाभ्यः जनेभ्यः बुद्धियादिभ्यश्च भो नमो नमः गणाभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो व्रातेभ्यः व्रातपतिभ्यश्च भो नमो नमः वृक्षेभ्यः वृषपतिभ्यश्च भो नमो नमो विरूपेभ्यः स्वरूपेभ्यश्च भो नमो नमः क्षीणाभ्यः जैनानिभ्यश्च भो नमो नमो रथेभ्यः रथेभ्यश्च भो नमो नमः तृभ्यः संग्राहितृभ्यश्च भो नमो नमो महद्भ्यः भो नमः नमस्ते भो नमो नमः कुलालेभ्यः भारभ्यश्च भो नमो नमो निकालेभ्यः भुजेभ्यः नमो नमः ध्वनिभ्यो भो नमः मृगाय भो नमो नमः तुभ्यः नमो नमो भवाय रुद्राय नमः द्रवाय बलबलाय नमो नीलग्रीवाय कंठाय नमः कपर्दिने च पृथकेशाय नमः राजाय ब्रह्मणे नमो गिरिधयाय च विष्टाय नमो विष्णुमाय घुमते च नमो शुभाय च वामनाय च नमो बृहते च बृहेयाय च नमो वृद्धाय च वृद्धे च नमो क्रियाय च प्रथमाय च नमः आश्वे च धीराय च नमः शीघ्राय च दिव्याय च नमः रुम्याय च वसवन्याय च नमः रुच्याय कल्याय च नमो भन्याय च वृक्षाय च नमः ध्रुवाय च ध्रुवाय च नमः सुकेडाय च सुरधाय च नमः सूराय च वभेदिने च नमः बिल्मिने च कवचिने च नमः पार्मणे च वरुधिने च नमः धृताय च धृतयनाय च नमः तुल्यारण्याय च नमः धृणविद्राय नमो निकङ्गिणे चेपतिमते दीक्षणे कवेताय च नमः धर्मणे च नमः श्रुत्याय कृत्याय च नमः काट्याय च नित्याय च नमः कुल्याय सत्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय चावट्याय च नमो विद्राय च नमो मेघ्याय च नमो वर्क्याय च वर्क्याय च नमो वाद्याय च रेक्म्याय च नमो वासुव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुडाय च नमः संगवचपताय च नमो उग्राय च भीमाय च नमः श्रीवधाय च दूरवधाय च नमो अन्द्रे जानीयासे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः वाध्याय च वाध्याय च नमः प्रतरणाय च उत्तरणाय च मदेध्याय च तुल्याय च नमः शिव्याय च हेन्द्याय च नमः सत्याय च प्रभाध्याय च नमः किंकोशिलाय च धृणाय च नमः कवर्धिने च उक्ताय च नमः हिरण्याय च बुद्ध्याय च नमः हृदयाय हृदयाय नमोश्चाय गोश्चाय नमः सुख्याय कर्त्याय नमः पाकुसुभ्याय च रस्याय च नमः लोप्याय च लप्याय च नमः उर्व्याय च लोप्याय च नमः वरुणाय च वरुणसुताय च नमः कुर्माणाय च विघ्नते च नमः किलाते च व्याकिलाते च नमः चतुर्ध्वा धनकृतश्च भो नमो नमो वाः हरिकेभ्यो देवानां नमो विद्याय धनयाय विनाशमृतदाय विजय नमस्ते भगवाः धात्री धात्री सहस्राणि।